ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 5 श्लोक 1। व्यक्त अव्यक्तम् इदं। व्यक्त अव्यक्तम् इदं। व्यक्त अव्यक्तम् इदं। व्यक्ताव्यक्तमिदं। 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 न किञ्चित् अभवत्। न किञ्चित् अभवत्। न किञ्चित् अभवत्। न किञ्चिदभवत्। न किञ्चिदभवत्। न किञ्चिदभवत्। प्राक् प्राकृतप्रक्षये। प्राक् प्राकृतप्रक्षये। प्राक् प्राकृतप्रक्षये। व्यक्ताव्यक्तमिदं। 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 न किञ्चिदभवत्। न किञ्चिदभवत्। न किञ्चिदभवत्। प्राक् प्राकृतप्रक्षये। प्राक् प्राकृतप्रक्षये। प्राक् प्राकृतप्रक्षये। व्यक्ताव्यक्तमिदं न किञ्चिदभवत्। व्यक्ताव्यक्तमिदं न किञ्चिदभवत्। व्यक्ताव्यक्तमिदं न किञ्चिदभवत्। प्राक् प्राकृतप्रक्षये। प्राक् प्राकृतप्रक्षये। प्राक् प्राकृतप्रक्षये। व्यक्ताव्यक्तमिदं न किञ्चिदभवत्। प्राक् प्राकृतप्रक्षये। व्यक्ताव्यक्तमिदं न किञ्चिदभवत्। प्राक् प्राकृतप्रक्षये। व्यक्ताव्यक्तमिदं न किञ्चिदभवत्। प्राक् प्राकृतप्रक्षये। मायायां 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 गुणसाम्य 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 रुद्धविकृतौ रुद्धविकृतौ रुद्धविकृतौ। गुणसाम्य रुद्धविकृतौ। गुणसाम्य रुद्धविकृतौ। गुणसाम्य रुद्धविकृतौ। मायायां गुणसाम्यरुद्धविकृतौ। मायायां गुणसाम्यरुद्धविकृतौ। मायायां गुणसाम्यरुद्धविकृतौ। त्वयि आगतायां लयं। त्वयि आगतायां लयं। त्वयि आगतायां लयं। त्वय्यागतायां लयं। त्वय्यागतायां लयं। त्वय्यागतायां लयं। मायायां गुणसाम्यरुद्धविकृतौ। मायायां गुणसाम्यरुद्धविकृतौ। मायायां गुणसाम्यरुद्धविकृतौ। त्वय्यागतायां लयं। त्वय्यागतायां लयं। त्वय्यागतायां लयं। मायायां गुणसाम्यरुद्धविकृतौ। त्वय्यागतायां लयं। मायायां गुणसाम्यरुद्धविकृतौ। त्वय्यागतायां लयं। मायायां गुणसाम्यरुद्धविकृतौ। त्वय्यागतायां लयं। व्यक्ताव्यक्तमिदं न किञ्चिदभवत्। प्राक् प्राकृतप्रक्षये। व्यक्ताव्यक्तमिदं न किञ्चिदभवत्। प्राक् प्राकृतप्रक्षये। व्यक्ताव्यक्तमिदम् इदं न किञ्चिदभवत्। प्राक् प्राकृतप्रक्षये। मायायां गुणसाम्यरुद्धविकृतौ। त्वय्यागतायां लयं। मायायां गुणसाम्यरुद्धविकृतौ। त्वय्यागतायां लयं। मायायां गुणसाम्यरुद्धविकृतौ। त्वय्यागतायां लयं। व्यक्ताव्यक्तमिदं न किञ्चिदभवत्। प्राक् प्राकृतप्रक्षये। मायायां गुणसाम्यरुद्धौ विकृतौ। त्वय्यागतायां लयं। व्यक्ताव्यक्तमिदं न किञ्चिदभवत्। प्राक् प्राकृतप्रक्षये। मायायां गुणसाम्यरुद्धविकृतौ। त्वय्यागतायां लयं। व्यक्ताव्यक्तमिदं न किञ्चिदभवत्। प्राक् प्राकृतप्रक्षये। मायायां गुणसाम्यरुद्धविकृतौ। त्वय्यागतायां लयं। नो मृत्युः च नो मृत्युः च नो मृत्युः च नो मृत्युश्च नो मृत्युश्च नो मृत्युश्च
तदा अमृतं च तदा अमृतं च तदा अमृतं च तदामृतं च तदामृतं च तदामृतं च समभूत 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 न अह्नः न अह्नः न अह्नः न रात्रे न रात्रेः न रात्रेः स्थितिः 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 नो मृत्युश्च तदामृतं च नो मृत्युश्च तदामृतं च नो मृत्यश्च तदामृतं च समभूत न अह्नः समभूत न अह्नः समभूत न अह्नः समभून्नाह्नो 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 न रात्रे स्थितिः न रात्रे स्थितिः न रात्रे स्थितिः नो मृत्यश्च तदामृतं च नो मृत्यश्च तदामृतं च नो मृत्यश्च तदामृतं च सम्भून्नाह्नो न रात्रे स्थितिः सम्भून्नाह्नो न रात्रे स्थितिः सम्भून्नाह्नो न रात्रे स्थितिः नो मृत्यश्च तदामृतं च सम्भून्नाह्नो न रात्रे स्थितिः नो मृत्युश्च तदामृतं च सम्भून्नाह्नो न रात्रे स्थितिः तत्र एकः तत्र एकः तत्र एकः त्वम् अशिष्यथाः त्वम् अशिष्यथाः त्वम् अशिष्यथाः त्वमशिष्यथाः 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 तत्र एकः त्वमशिष्यथाः तत्र एकः त्वमशिष्यथाः तत्र एकः त्वमशिष्यथाः तत्रैकस्वमशिष्यथाः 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 किल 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 परानन्दप्रकाश आत्मना परानन्दप्रकाश आत्मना परानन्दप्रकाश आत्मना परानन्दप्रकाशात्मना परानन्दप्रकाशात्मना तत्रैकस्वमशिष्यथाः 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 किल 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 परानन्दप्रकाशात्मना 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 तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना नो मृत्यश्च तदामृतं च सम्भून्नाह्नो न रात्रे स्थितिः नो मृत्यश्च तदामृतं च सम्भून्नाह्नो न रात्रे स्थितिः नो मृत्यश्च तदामृतं च सम्भून्नाह्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना नो मृत्यश्च तदामृतं च सम्भून्नाह्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना नो मृत्यश्च तदामृतं च सम्भून्नाह्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना नो मृत्यश्च तदामृतं च सम्भून्नाह्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये
मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयम् मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयम् मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयम् व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयम् व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयम् व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयम् नो मृत्युश्च तदामृतं च सम्भून् नाह्नो न रात्रे स्थितिः नो मृत्युश्च तदामृतं च सम्भून् नाह्नो न रात्रे स्थितिः नो मृत्युश्च तदामृतं च सम्भून् नाह्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना नो मृत्युश्च तदामृतं च सम्भून् नाह्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना नो मृत्युश्च तदामृतं च सम्भून् न आह्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना नो मृत्युश्च तदामृतं च सम्भून् नाह्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयम् नो मृत्युश्च तदामृतं च सम्भून् नाह्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयम् नो मृत्युश्च तदामृतं च सम्भून् नाह्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयम् नो मृत्युश्च तदामृतश्च सम्भून् नाह्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयम् नो मृत्युश्च तदामृतं च सम्भून् नाह्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयम् नो मृत्युश्च तदामृतं च सम्भून् नाह्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना